ईपीजी पाठशालायां समेषां भवतां स्वागतम्। अहं प्रभाकर प्रसादः, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सर्वदर्शन विभागे सहायकाध्यापकः। अद्य अर्थसंग्रहस्य चतुर्थपाठः अर्थात् अन्तिमभागः प्रचलति। अर्थसंग्रहे वेदवाक्यानां पञ्चविधत्वं स्वीकृतं। विधिः, मंत्रः, नामधेयम्, अर्थवादः, निषेधः इति। तत्र विधिमन्त्रयोः विवेचनं गतपाठे समाप्तम्। इदानीं नामधेयस्य विवेचनं, तदनन्तरं प्रतिषेधस्य अर्थात् निषेधस्य विचारः, तदनन्तरम् अर्थवादस्य विचारः, ग्रन्थोपसंहारः करिष्यते। तत्र नामधेयम् इति चेत् परिचायकम् उद्भिदादिशब्दानां कर्मनामत्वेन प्रामाण्यं स्वीक्रियते। तत्र नामधेयत्वस्वीकारे किं बीजं, मत्वर्थलक्षणभयात् नामधेयं कुत्र, वाक्यभेदभयात् नामधेयं कुत्र, तत्प्रख्यन्यायात् नामधेयं कुत्र, तद्व्यपदेशन्यायात् नामधेयं कुत्र इति नामधेयस्वीकारे निमित्तानि अत्र विचारयिष्यन्ते। तदनन्तरं निषेधस्य प्रतिषेधपरिविदासभेदेन दैविध्यं विविच्यते। तदनु अर्थवादानां किं लक्षणम्, अर्थवादानां कथं प्रामाण्यं, के च अर्थवादभेदाः इति च उपपादयिष्यन्ते। अर्थवादः स्तुतिनिन्दान्यतरबोधः, तस्यापि प्रामाण्यम् अस्त्येव विध्येकवाक्यतया इति उपपाद्य ग्रन्थोपसंहारः करिष्यते। मन्त्रात्मकस्य वेदभागस्य यथायथं प्रयोजनवत्वम् उपपाद्य क्रमप्राप्तं नामधेयानां प्रयोजनवत्वम् उपपादयते। नामधेयानां विधेयार्थपरिच्छेदकतया अर्थवत्वम्। उद्भिदायेत पशुकामः इत्यत्र उद्भिश्शब्दः कर्मनामधेयम्। तेन विधेयस्य यागविशेषस्य अर्थपरिच्छेदः इतरयागापेक्षया व्यावृत्तिः क्रियते। अनेन वाक्येन प्रमाणान्तरेण अप्राप्तत्वात् पशुरूपफलोद्देशेन यागः विधीयते। कोऽसौ यागः इति यागविशेषापेक्षायाम् उद्भिश्शब्दात् उद्भिन्नामकः यागः ज्ञायते। उद्भिदा यागेन पशुं भावयेद् इत्यत्र धात्वर्थसामानाधिकरण्येन नामधेयान्वयः। नामधेयत्वाङ्गीकारे निमित्तचतुष्टयं, तच्च मत्वर्थलक्षणाभयात्, वाक्यभेदभयात्, तत्प्रख्यन्यायात्, तत्प्रख्यशास्त्रात्, तद्व्यपदेशाश्चेति चतुर्धा निमित्तं निरूप्यते। मत्वर्थलक्षणाप्रसंगरूपं निमित्तम्। उद्भिदायेत पशुकामः इत्यत्र उद्भिश्शब्दस्य गुणसमर्पकत्वे यागस्यापि अप्राप्तत्वात् गुणविशिष्टकर्मविधानं वक्तव्यं। तदा च मत्वर्थलक्षणा अनिवार्या। अत्र गुणविधिनामधेयत्वयोः शब्दनिर्वचनसाम्यात् न निर्णयः इति चेत् सामानादिकरण्यस्य निर्णायकत्वात्। उद्भिन्नामकेन यागेन पशुफलं भावयेद् इत्युक्ते सामानादिकरण्यं लभ्यते। गुणविधित्वपक्षे उद्भिद्यते विदार्यते भूमिः अनेन इति उद्भिश्शब्दः खनित्ररूपसाधनवाचकः। एवञ्च खनित्रेण साध्यो यो यागः तेन पशुं भावयेत् इति वैयधिकरण्यं स्यात्। अनेन वाक्येन ज्योतिष्टोमे खनित्ररूपो गुणो विधातुं न शक्यते। तस्य सोमेन यजेत इति उत्पत्तिशिष्टसोमद्रव्यावरुद्धत्वात्। यदि गुणविधिः स्यात् कर्मणः अपि अप्राप्तत्वेन अनेन गुणविशिष्टं कर्म विधीयते इति वक्तव्यम्। अन्यथा वाक्यभेदप्रसङ्गः। गुणविधित्वे मत्वर्थलक्षणा उद्भिद्वता यागेन पशुं भावयेत् इति वाक्यार्थः। वाक्यभेदप्रसङ्गात् क्रमनामधेयत्वं। चित्रयायेत पशुकामः इत्यत्र चित्राशब्दस्य कर्मनामत्वं वाक्यभेदभयात्। अनेन गुणविशिष्टयागविधानं न सम्भवति। दधि मधु घृत पयोधानाः उदकं
तण्डुलाः तत्संसृष्टं प्राजापत्यम् इत्यनेन गुणस्य प्राप्तत्वात् उत्पत्तिवाक्ये गुणस्य प्राप्तत्वात् न गुणान्तरं विधातुं शक्यते। यागस्य गुणेन फलेन च साकं संबंधे विद्यावृत्तिलक्षणो वाक्यभेदः स्यात्। तस्मात् चित्रापदं कर्मनामधेयम्। चित्रापदस्य धात्वर्थे सामानाधिकरणेन अन्वयः चित्रानामकयागेन पशुं भावयेत् इति बहुधा। दध्यादि अनेकद्रव्यसाध्यत्वेन चित्राशब्दस्य अत्र प्रवृत्तिः संगच्छते। तत्प्रक्षशास्त्ररूपं निमित्तम्। अग्निहोत्रं जुहोति इत्यत्र अग्निहोत्रशब्दस्य कर्मनामत्वं तत्प्रक्षशास्त्रात् तस्य विधिस्थितस्य गुणस्य प्रख्यस्य प्रख्यापकस्य प्रापकस्य शास्त्रान्तरस्य विद्यमानत्वात् इति यावत्। तत्प्रख्यञ्चान्यशास्त्रम् इति जैमिनिसूत्रम्। ननु गुणविधिर्भवतु अग्निहोत्रपदमिति वाच्यं। तथा हि अग्नौ होत्रं होमः इति सप्तमी समासमङ्गीकृत्य होमाधाररूपः अग्निः अनेन विधीयते इत्युच्यते। यदा हवनीये जुहोति इत्यनेन प्राप्तत्वा न पुनः आचारविधानं। तर्हि अग्नेहोत्रं होमः इति चतुर्थी समासमङ्गीकृत्य अग्निरूपः देवतागुणः विधीयते इत्युच्यते। मन्त्रवर्णेनैव देवतायाः प्राप्तत्वात् न पुनर्विधानं संभवति। अत्र च अग्निर्ज्योतिर्ज्योतिरग्निस्वाहा इति सायं जुहोति इत्यनेन प्राप्तम् अग्निम् अनूद्य यदग्ने च प्रजापते च सायं जुहोति इत्यनेन अग्निसमुचितप्रजापतिविधानम्। एवमेव सूर्यो ज्योतिर्ज्योतिस्सूर्यस्वाहा इत्यनेन प्राप्तसूर्यदेवतामनूद्य यस्सूर्याय च प्रजापते च प्रातः इति तत्समुचितप्रजापतिविधानं। तद्व्यपदेशेन कर्मनामधेयत्वं। शेनेनाभिचरन्यजेत इत्यत्र शेनशब्दस्य कर्मनामधेयत्वं तद्व्यपदेशात्। तेन व्यपदेशात् उपमानात् तदन्यतानोपत्य शेनशब्दः कर्मनामधेयमिति यावत्। तद्व्यपदेशाश्च इति जैमिनिसूत्रम्। यद्विधेयं तस्य स्तुतिर्भवति। यद्यत्र शेनो विधेयः तदा अर्थवादेन तस्यैव स्तुतिः कार्या। अत्र यथा शेनो निपत्यादत्ते एवं दिशन्तं भ्रातव्यम् इति अनेन शेनः स्तोतुं न शक्यते। यदा शेनसंज्ञको यागः विधीयते तदा अर्थवादेन शेनपक्षिणः उपमानेन तस्य स्तुतिः कर्तुं शक्यते इति शेनशब्दः कर्मनामधेयं तद्व्यपदेशात्। उत्पत्तिशिष्ट गुणबलीयत्वमपि पंचमं नामधेयनिमित्तमिति केचन अभिप्रयन्ति। किन्तु तस्य तत्प्रक्षशास्त्रादेव गतार्थत्वेन अतिरिक्तनिमित्तकल्पनं न संभवति इति अर्थसंग्रहकाराणाम् अभिप्रायः। निषेधमीमांसा। मत्वर्थलक्षणादिनिमित्तचतुष्टय निरूपणेन नामधेयस्य विधेयार्थपरिच्छेदकतया अर्थवत्वं निरूप्य वेदस्य पंचमविभागस्य निषेधाख्यस्य अर्थवत्वनिरूपणाय निषेधानां लक्षणं स्वरूपं तेषां निवर्तनाबोधकत्वं पुरुषार्थानुबन्धित्वं च बोधयितुम् उपक्रमते निषेधो नाम इति अर्थसंग्रहग्रन्थे। पुरुषस्य निवर्तकं वाक्यं। निषेधवाक्यानाम् अनर्थहेतुक्रियानिवृत्तिजनकत्वेनैव अर्थवत्वं। नकलञ्जं भक्षेत् इत्यादि निषेधवाक्यानाम् अनर्थहेतुभूतकलञ्जभक्षणादिक्रियायाः सकाशात् पुरुषस्य निवृत्तिजनकत्वेनैव अर्थवत्वं। न तु अत्र किञ्चित् कर्तव्यताप्रतिपादकत्वेन। यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादि विधिः प्रवर्तनां प्रतिपादयति। स्वर्गप्रवर्तकत्वनिर्वाहार्थं यागादेः स्वर्गादि इष्टसाधनत्वम् आक्षेपन् पुरुषं तत्र प्रवर्तयति। यागादौ इष्टसाधनता ज्ञानजननद्वारा यजेत इत्यादौ विधिः पुरुषं तत्र प्रवर्तयति। तथैव नकलञ्जं भक्ष्ये इत्यादि निषेधोपि निवर्तनां प्रतिपादयन् स्वविधिविधेयनिवर्तनायाः निवर्तकत्वनिर्वाहार्थं निषेध्यस्य कलञ्जभक्षणादेः परानिष्टसाधनत्वम् आक्षेपन् पुरुषं ततः निवर्तयति। निषेधवाक्यानां निवर्तनाप्रतिपादकत्वं। निषेधवाक्यानि कथं निवर्तनां प्रतिपादयति इति चेत् नकलञ्जं भक्षेत् इत्यत्र अव्यवधानेन नयर्थस्य अभावस्य धात्वर्थेनान्वये धात्वर्थवर्जनकर्तव्यता एव वाक्यार्थत्वेन प्रतीयते। यथा
यजेत इत्यादौ यागकर्तव्यता वाक्यार्थः तथा निषेधेषु तत्तद्धात्वर्थवर्जनकर्तव्यता वाक्यार्थः न तु निवर्तना इति चेत् न तावदत्र धात्वर्थस्य नयर्थेन अन्वयः व्यवधानेपि नयर्थस्य पार्श्वस्थितं धात्वर्थं परित्यज्य प्रत्ययार्थे भावनायामेव अन्वयः न हि अन्योपसर्जनत्वेन उपस्थितम् अन्यत्र अन्वयति अन्यथा राजपुरुषमानया इत्यादौ अन्यत्र पुरुषपदार्थे उपसर्जनत्वेन अन्वितस्य अन्यत्र प्रधाननयनक्रियायाम् अन्वयः स्यात् अतः प्रत्ययार्थे एव नयर्थस्य अन्वयः धात्वर्थस्य प्रत्ययार्थभावनायाम् उपसर्जनत्वेन अन्वयात् तत्रापि आख्यातप्रत्ययेन अर्थभावना बोध्यते लिङ्त्वांशेन शब्दभावना बोध्यते तत्र कस्यां भावनायाम् इति जिज्ञासायाम् आख्यातार्थ अर्थभावनायाः लिङ्गर्थप्रवर्तनायाम् उपसर्जनत्वेन साध्यत्वेन अन्वयातो सर्वापेक्षायां प्रधानभूतायां शब्दभावनायामेव नयर्थस्य अभावस्य उपसर्जनत्वेन अन्वयः शब्दभावनारूपस्य प्रवर्तनाविशेषस्य लिङ् प्रत्ययार्थस्य नयर्थभावनायान अन्वये सिद्धे नयः प्रत्ययार्थभूत प्रवर्तनाविरोधी निवर्तनाबोधकत्वप्रदर्शनार्थं प्रथमं नयः स्वभावः प्रदर्श्यते नयः एष स्वभावः यत् स्वसंभिव्याहृतपदबोध्यार्थप्रतियोगिका अभावबोधकत्वं यथा घटो नास्ति इत्यादौ अस्तीति शब्दसंविव्याहृते नयि घटसत्वविरोधी घटासत्वं बोधयति एवं लिङ्गसंविव्याहृतो नै लिङ्गर्थप्रवर्तनाविरोधिनीं निवर्तनामेव बोधयति विधिवाक्यश्रवणे अयं मां प्रवर्तयति इति नियमेन प्रतीतिर्जायते तत्र प्रमाणं विधिनिमन्त्रणामन्त्रणादीष्टसंप्रश्नप्रार्थनेषु लिङ् इति पाणिनीय अनुशासनमेव तद्वत् निषेधवाक्यश्रवणे च अयं मां प्रवर्तयति इति नियमेन प्रतीतिर्जायते तस्मात् न कलञ्जं भक्ष्येत् इत्यादि निषेधवाक्यस्थले कलञ्जकर्मक भक्षणकर्णिका कृतिः निवर्तना विषयः इति एवं सर्वत्र निषेधवाक्येषु निवर्तनाया एव वाक्यार्थत्वे विधिनिषेधयोः भिन्नार्थत्वम् अपि उपन्नं भवति हननादि वर्जनकर्तव्यता वाक्यार्थः निषेधवाक्येषु इति पक्षे तु कर्तव्यतायाः उभयत्र प्रतिपाद्यत्वात् तयोरेकार्थत्वं स्यात् तत् न युक्तं तदुक्तं भट्टपादैः अन्तरं यादृशं लोके ब्रह्महत्याश्वमेधयोः दृश्यते तादृगे वेह विधानप्रतिषेधयोः तस्मात् निषेधस्थले निवर्तनेव वाक्यार्थः यदा तु नयर्थस्य अभावस्य प्रत्ययार्थप्रवर्तनायाम् अन्वये किञ्चित् बाधकं वर्तते तदा नयर्थस्य धात्वर्थे एव अन्वयः परिदासविचारः तच्च प्रत्ययार्थे नयर्थान्वये विद्यमानं बाधकं द्विविधं प्रथमं तस्य व्रतमित्युपक्रमः द्वितीयं विकल्पप्रसक्तिः प्रथमं नेख्येतोद्यन्तमित्यत्र तस्य व्रतमित्युपक्रम्य एतद्वाक्यश्रवणातो अतः तत्र परिविदासः आश्रीयते तस्य स्नातकस्य ब्रह्मचारिविशेषस्य व्रतं प्रजापतिदेवताकम् आदित्यानीक्षणसङ्कल्पादिकं किञ्चित् अनुष्ठेयं कर्तव्यत्वेन विहितं व्रतशब्दस्य कर्तव्यार्थप्रतिपादनात् यथा नेख्येतोद्यन्तमादित्यं नास्तं यन्तं कदाचन नोपरक्तं न वारिस्तं न मध्यं न वधो गतम् व्रतशब्दः कर्तव्यार्थे रूढः तस्य व्रतम् इत्यत्र स्नातकस्य व्रतानां कर्तव्यत्वेन उपक्रमः लभ्यते उपक्रमवाक्ये स्नातकानुष्ठेयव्रतान्येव प्रतिज्ञातानि कानि तानि व्रतानि इत्यपेक्षायां पठ्यते नेख्येतोद्यन्तम् इत्यादिना अत्र कर्तव्यरूपः कच्चिदर्थो वक्तव्यः स च कर्तव्यार्थ एव वक्तव्यः स च परिविदासपक्षे एव उपद्यते निषेधपक्षे तु न संगच्छते यदि नेख्येतोद्यन्तमित्यादौ कर्तव्यरूपस्य अर्थस्य प्रतिपादनं यदि न स्यात् तदा पूर्वोत्तरवाक्योः एकवाक्यत्वं न स्यात् तस्य व्रतमिति नेख्येतोद्यन्तमादित्यम् इति च उपक्रमोपसंहारवाक्ययोः एकवाक्यत्वं बाध्येत तथा च नयर्थस्य न प्रत्ययार्थेनान्वयः कर्तव्यार्थानवबोधनात् यद्यत्र नेख्येतोद्यन्तमित्यादौ कर्तव्यरूपार्थस्य प्रतिपादनीयत्वं स्यात् तदा नयर्थस्य प्रत्ययार्थान्वयावकाशो न भवति प्रत्ययार्थान्वितस्य नयः
प्रत्ययार्थावबोधकत्वानङ्गीकारे कोऽर्थः तेन अवबोध्यते इति चेत् विध्यर्थः प्रवर्तना। प्रवर्तना विरोधी निवर्तना एव निषेधस्थले बोध्यते, किन्तु निवर्तनायाः कर्तव्यार्थत्वबोधकत्वं नास्ति। तदा च प्रत्ययेन अन्वयासंभवे प्रत्ययसम्बन्धं परित्यज्य नै धातुना सह सम्बध्यते। धात्वर्थेन सम्बद्धः नै निषेधं न बोधयति। नामधातुभ्यां योगे तु नयः न निषेधकत्वं, तयोः नामधातोः अविधायकत्वात् तदुक्तं। नामधात्वर्थयोगे तु नैव नै प्रतिषेधकः वदतो ब्राह्मणा धर्मा वन्यमात्रविरोधिनौ इति। ततश्च नेख्येतोद्यन्तमादित्यम् इत्यत्र नयो धात्वर्थेन सम्बन्धात् नया धात्वर्थेक्षणविरोधी कश्चन अर्थः प्रतिपाद्यते। यद्यपि नयो अभावे एव शक्तिः तथा च ईक्षणाभावे एव बोध्यते, न तु तस्य तद्विरोध्यर्थः। तदन्य तद्विरुद्ध तदभावेषु नै इति स्मरणं तु प्रतीत्यभिप्रायं न शक्त्यभिप्रायं। तथापि नेख्येतेत्यत्र प्रत्ययस्य नया सम्बन्धाभावेपि तेन कश्चन अर्थो विधेयः स्वीकर्तव्यः। तत्र न तावत् धात्वर्थस्य विधानं सम्भवति नया तदभावबोधनात्, नापि धात्वर्थाभावः विधीयते इति शक्यम् अभावस्य अविधेयत्वात्। तस्मात् अत्र पर्युदासः आश्रीयते। तदा च धात्वर्थेक्षणविरोधी कश्चन विधानयोग्योऽर्थः नया लक्षणया प्रतिपाद्यते। स च विधानयोग्यः पदार्थो अनीक्षणसङ्कल्प एव। तस्य सङ्कल्पस्य ईक्षणविरोधित्वात् कर्तव्यत्वसम्भवाच्च। ततश्च स एव सङ्कल्पोऽत्र अनुष्ठेयत्वेन विधीयते इत्यभिप्रायेण पर्युदासस्य आवश्यकत्वात् प्रत्ययाद् अवतारितस्य नयः धातुसम्बन्धेन धात्वर्थविरोध्यनीक्षणसङ्कल्पप्रतिपादकत्वम् अङ्गीकर्तव्यम्। स्वसमभिव्याहृतपदार्थाभाव एव नयः स्वशक्त्यार्थो भवति। तथा च स्वसम्बध्यमानधात्वर्थाभावं शक्त्या प्रतिपादयन् नै तदभावसम्बन्धिनं लक्षणया प्रतिपादयति। तदभावतद्विरोधिनोः सम्बन्धस्य सम्भवात्। तथा च उद्यन्तम् अस्तम्यन्तं च आदित्यं नेक्षिष्ये इत्येवं रूपः अत्र अनुष्ठेयत्वेन विधीयमानो नया लक्षणया प्रतिपाद्यते। तस्य अनीक्षणसङ्कल्पस्य कर्तव्यत्वरूपेण विरोधात्। पर्युदासपक्षे नेख्येतोद्यन्तमादित्यम् इत्यस्य उद्यदादित्यविषयक अनीक्षणसङ्कल्पेन भावेत् इति वाक्यार्थः सम्पद्यते। वाक्ये फलाश्रवणात् पर्युदासपक्षे फलं कल्पनीयं स्यात्। तदा च गौरवं स्यादेव इति चेत् वाक्यशेषावगतफलमेव अत्र भाव्यतया अन्वेति। सन्निधौ श्रूयते वाक्यशेषः एतावता हैनसा वियुक्तो भवति इति। एनसा वियुक्तो भवति इति पापेन विरहितो भवति इत्यर्थः। यत् फलं न श्रूयते तत्र विश्वजिन्यायेन फलं कल्पनीयमिति सिद्धान्तः। यत्र वाक्यशेषः श्रूयते तत्र वाक्यशेषबोधितस्य फलस्य भावनायां साध्यत्वेन अन्वयः अङ्गीक्रियते रात्रिसप्तन्यायेन। तदेव लाघवं। यथा ज्योतिर्गौरायुः इति त्रयः भवन्ति इति वाक्यविहितरात्रिसप्तसन्निधौ श्रूयते प्रतिष्ठन्ति हवाय एता रात्रिरूपयन्ते इति वाक्यशेषः। तदनुरोधेन तत्र प्रतिष्ठाफलं कल्पितं लाघवात्। सन्निधौ सुतवाक्यशेषगतस्य फलस्य कल्पने सम्बन्धमात्रं कल्पनीयं भवति। विश्वजिन्याये तु फलमपि कल्पनीयं तत्सम्बन्धोऽपि कल्पनीयः इति गौरवं स्यात्। अतः यत्र सन्निधौ वाक्यशेषः श्रुतः तत्र विश्वजिन्यायेन फलकल्पनापेक्षया रात्रिसप्तन्यायेन फलकल्पनं लाघवं भवति। तथा च अत्र वाक्यशेषबोधितपापक्षयस्यैव फलत्वेन कल्पनं लाघवं भवति। तस्यैव पापख्याख्यस्य फलस्य अर्थभावनायां भाव्यत्वेन अन्वयः। तदा च पूर्वोत्तरवाक्ययोः एकवाक्यत्वं सम्भवति। नेख्येतोद्यन्तमादित्यम् इत्यत्र अनीक्षणसङ्कल्परूपस्य अनुष्ठेयस्य प्रतिपादने तस्य व्रतमिति स्नातकव्रतस्य उपक्रमवाक्येन सह नेख्येते इत्यादि उत्तरवाक्यस्य एकवाक्यत्वम् उपपन्नं भवति। ननु धात्वर्थ ईक्षणविरोधिनो बहवः पदार्थाः अनुष्ठेयाः सन्ति। ततश्च कथमत्र वाक्ये अनीक्षणसङ्कल्पस्यैव भावनायां करणत्वेन अन्वयः स्वीक्रियते इति चेत् यद्यपि पदार्थान्तराणां पठेन चक्षुषो
पिधानादिरूपाणां धात्वर्थेक्षणविरोधित्वं सम्भवति। तथापि कायिकवाचिकव्यापारविशेषाणाम् अत्र अप्रतीयमानत्वात् मानसव्यापारस्य च प्रतिषेध्याभावाच्च संकल्प एव मानसव्यापारविशेषोऽत्र परिशेषात् लभ्यते। पठादिना चक्षुषो पिधानादिरूपस्य पदार्थान्तरस्य कर्तव्यताभावेन कर्तव्यत्वेन विवक्षासंभवेन सर्वक्रियाविनाभूतस्य धात्वर्थेक्षणविरोधि पदार्थान्तरस्य नेक्ष्येते इत्यादौ प्रकृते भावनान्वययोग्यत्वम् उपपद्यते। तथा च धात्वर्थेक्षणविरोध्यनीक्षणसंकल्पस्यैव भावनान्वययोग्यता सम्भवति, तस्य सर्वक्रियाविनाभूतत्वसम्भवात्। अतः भावनान्वययोग्यस्य तस्य अनीक्षणसंकल्पस्यैव भावनायां करणत्वेन अन्वयः। तथा च नेक्ष्येतोद्यन्तमादित्यम् इत्यत्र उद्यदादित्यविषयक अनीक्षणसंकल्पेन पापक्षयं भावयेत् इति वाक्यार्थः। तस्य व्रतमिति उपक्रमस्य अविरोधः सम्भवति। अतः तस्य व्रतमित्युपक्रमातो नेक्ष्येतोद्यन्तमित्यत्र न प्रतिषेधः, किन्तु परियुदास एव। विकल्पप्रसक्त्या परियुदासाश्रयणं नयर्थस्य प्रत्ययार्थेन अन्वये विकल्पप्रसक्तिरूपस्य बाधकस्य प्रतिषेधविघटनेन परियुदासनामकत्वप्रदर्शनार्थं यद्विषयम् उपादेयते द्वितीयं ये दिशो ये यजामहं करोति नानुयाजेषु इत्यादौ। अत्र विकल्पप्रसक्तौ परियुदासाश्रयणं येतिसो यागसामान्ये ये यजामहे इति पदं संयुज्य याज्यानुवाक्यं पठति होता इति तदर्थः। किन्तु दर्शपूर्णमासाङ्गेषु अनुयायेषु न कर्तव्यं, तद्भिन्ने सर्वत्र होमेषु इदं पदं प्रयुज्यैव याज्यानुवाक्या पठनीया इति स्थितिः। यद् अस्मिन् वाक्ये नयर्थस्य प्रत्ययार्थेन स अन्वयः, तदा अनुयायेषु ये यजामहे इति मन्त्रस्य प्रतिषेधः स्यात्। अनुयायेषु यजामहे न कुर्यात्। यदि प्रतिषेधः अङ्गीक्रियते प्रथमतः प्राप्तिर्वक्तव्यः, प्राप्ते सति प्रतिषेधात्। प्राप्तिश्च ययतिषु यजामहं करोति इत्यनेन वेदवाक्येनैव भवति। शास्त्रप्राप्तस्य शास्त्रान्तरेण प्रतिषेधे विकल्पः न तु बाधः। यत्र तु दुर्बलप्रमाणेन प्राप्तिः प्रबलप्रमाणेन च प्रतिषेधः, तदा बाध्यबाधकभावः। यथा रागतः हननादौ प्रवृत्तं पुरुषं हननादिप्राप्तमूलभूतरागस्य बाधेन ततः न हन्तव्य इत्याशास्त्रं निवर्तनां बोधयति। तथा येतिषु यजामहं करोतीति शास्त्रात् अनुयायेषु अनुष्ठानकाले येतित्वसामान्येन यजामहे इति मन्त्रस्य उच्चारणे प्रवृत्तं पुरुषं तत्प्राप्तिमूलभूतस्य शास्त्रस्य यागसामान्ये ये यजामहे इति मन्त्रप्रापकस्य अनुयायेषु बाधेन ततः नानुयायेषु ये यजामहं करोति इति शास्त्रं निवर्तयति। इति कथं न शास्त्रप्राप्तस्य बाधः स्यात् इति ये यजामहम् इति वैदिकप्राप्तिमूलशास्त्रात् यतिषु ये यजामहं करोति इत्येवं रूपात्। एवं नानुयायेषु यजामहं करोति इत्येवं रूपेण वैदिकप्राप्तिमूलस्य शास्त्रस्य बाधो न सम्भवति। तथा च यथा हननादिप्राप्तिमूलरागस्य भ्रान्तिनिमित्तस्य शास्त्रेण बाधो भवति शास्त्रस्य प्रबलत्वात्, प्रबलेन दुर्बलस्य बाधः, तथा प्राप्तशास्त्रस्य शास्त्रान्तरेण बाधो न सम्भवति, किन्तु विकल्प एव। समफलयोरेव विकल्प इति न्यायात्। निषेधशास्त्रस्य निषेध्यप्राप्तिसापेक्षत्वेन तत्प्रापकस्य अबाधकत्वात्। पदे जुहोति इति सामान्यशास्त्रम्, आहवनीये जुहोति इति विशेषशास्त्रम्। अत्र पदे जुहोति इति पदादिकरणकहोमविधायकविशेषशास्त्रेण यद् आहवनीये जुहोति इति आहवनीयादिकरणकहोमविधायकसामान्यशास्त्रस्य बाधः क्रियते। तथा अनुयायेषु ये यजामहमन्त्रप्रतिषेधकेन नानुयायेषु इति विशेषशास्त्रेण यागसामान्ये तन्मात्रविधायकस्य सामान्यशास्त्रस्य बाधः भवेत् इति चेत् शास्त्रयोरेकविषये बाध्यबाधकभावे परस्परनिरपेक्षत्वं हेतुः। पदे जुहोति इति पदशास्त्रस्य पदादिकरणहोमस्वरूपस्वार्थविधानार्थम् आहवनीयशास्त्रस्य निरपेक्षत्वं। नानुयाजेषु इति अनुयाजेषु ये यजामहमन्त्रप्रतिषेधशास्त्रस्य तत्र प्रतिषेध्यस्य मन्त्रस्य प्राप्त्यर्थं येति सामान्ये तादृशमन्त्रविधायकसामान्यशास्त्रसापेक्षत्वम् अस्ति इति पदशास्त्राहवनीयशास्त्रयोः यथा बाध्यबाधकभावः वर्तते तदपेक्षया प्रकृते वैलक्षण्यं वर्तते इति दृष्टान्तदाष्टान्तिकयोः वैषम्यं। प्रतिषेधशास्त्रस्य विशेषविषयत्वेन विशेषशास्त्रत्वेन प्रबलत्वात्
विधिशास्त्रस्यापि उपजीव्यत्वा प्रबलत्वमिति प्रतिषेधशास्त्रेण विधिशास्त्रस्य अत्यन्तभादो न युक्तः समफलत्वात् उभयोः शास्त्रयोः तदा च विकल्प एव स्यात् समफलयोरेव विकल्प इति न्यायात् स च न युक्तः तथा च मन्त्रविधायकशास्त्रस्य तत्प्रतिषेधकशास्त्रेण बाधायोगात् विहितस्यापि तेन प्रतिषेधे विकल्प एव स्यान्न बाधः विकल्पो भवतु काहानेति चेत् विकल्पस्वीकारे शास्त्रस्य पाक्षिक अप्रामाण्यप्रसङ्गः यथा व्रीहिविर्यजेत यवे यजेत इति व्रीहिविर्यागानुष्ठानसमये यवशास्त्रस्य न प्रामाण्यं सम्भवति तथा येतिषु यजामहं करोति इति ये यजामः विधायकशास्त्रानुसारेण ये यजामहम् इति मन्त्रस्य अनुयायेषु उच्चारणसमये तत्प्रतिषेधकशास्त्रस्य नानुयायेषु इत्यस्य प्रामाण्यं न सम्भवति किञ्च विकल्पपक्षे द्विरदृष्टकल्पनाप्रसङ्गोऽपि स्यात् विधिशास्त्रात् एवम् अवगम्यते यदनुयायेषु ये यजामः इति मन्त्रस्य करणे कश्चन उपकारो भवति इति प्रतिषेधशास्त्रापि तत्र तद् अकरणात् कश्चन उपकारो भवति दर्शपूर्णमासयोः अनर्थवदनाकरणादिजन्योपकारवत् इत्यवगम्यते तच्च उपकारद्वयम् अदृष्टरूपमिति द्विरदृष्टकल्पनाप्रसङ्गः विधिवाक्यबोधितस्य विधेः अथवा विधानवत् प्रतिषेधस्यापि अदृष्टपुरुषार्थसम्पादकत्वात् वेदवाक्यस्य पाक्षिकाप्रामाण्ये च अध्ययनविधिबोधितस्य सर्वस्यापि वेदस्य अध्ययनविधिपरिगृहीतस्य प्रयोजनविशिष्टार्थबोधकत्वं बाध्यते अपि च विकल्पे सति प्राप्तप्रामाण्यपरित्यागादिरूपा अष्टौ दोषाः सम्भवन्ति अत एव विकल्पस्य अष्टदोषदुष्टविकल्पापत्ति इत्युक्तम् अतः नात्र प्रतिषेधाश्रयणीयं तस्मात् नानुयायेषु इत्यादौ नयः अनुयायसम्बन्धमाश्रित्य पर्युदासेव आश्रयते तदा न दोषः एवञ्च अनुयायव्यतिरिक्तेषु सर्वेषु यागेषु ये यजामः इति मन्त्रं कुर्यात् नानुयायेषु ये यजामहं कुर्यात् इत्यस्य वाक्यस्य बोधः पर्युदासस्य तात्पर्यविषयत्वेन करोतेः अवतारितस्य नयो अनुयायशब्देन सम्बन्धसिद्धौ अयमर्थः सिद्ध्यति नयः अनुयायव्यतिरिक्ते लक्षण शक्यसम्बन्धो लक्षण अत्र सम्बन्धः कः इति चेत् अनुयायव्यतिरिक्ते अनुयायत्वाभावस्य सत्वात् शक्यसम्बन्धसम्भवेन लक्षणा सम्भवति नानुयायेषु ये यजामहं करोति इत्यत्र ये यजामहे इति मन्त्रविदौ तस्य अनुयायव्यतिरिक्तविषयत्वविधौ च वाक्यभेदः स्यात् अत्र वाक्ये ये यजामः इति न विधीयते यतिषु यजामहं करोति इत्यनेनैव प्राप्तत्वात् अतः यतिषु ये यजामहं करोति इति सामान्यशास्त्रप्राप्त ये यजामः इत्यनुवादेन तस्य अनुयायव्यतिरिक्तविषयत्वं विधीयते यतिषु ये यजामहं करोति इति यदि सामान्ये तद्विधायकशास्त्रप्राप्तमेव यजामः इति मन्त्रमनूद्य नानुयायेषु ये यजामहं करोति इत्यत्र तस्य अनुयायव्यतिरिक्तविषयता विधीयते तथा च यतिषु ये यजामः इत्यादि सामान्यशास्त्रस्य विशेषापेक्षिणो नानुयायेषु इत्यादि विशेषशास्त्रेण अनुयायव्यतिरिक्तविषयसमर्पणात् अनुयायव्यतिरिक्तयागेषु ये यजामः इति मन्त्रः कर्तव्यतया प्राप्तः अनुयायेषु तस्य कर्तव्यत्वेन प्राप्त्यभावात् अप्रतिषिद्धत्वाच्च नात्र विकल्पप्रसङ्गः सम्भवति लक्षणया अनुयायव्यतिरिक्तविषयसमर्पणाच्च न नानुयायेषु इत्यादि वाक्यस्य अप्रामाण्यं सम्भवति तस्मात् पर्युदासाश्रयणे बाधकाभावात् स एव स्वीकर्तव्यः तथा च सामान्यशास्त्रप्राप्त ये यजामः इत्यनुवादेन तस्य अनुयायव्यतिरिक्तविषयत्वं विधीयते यदि यतिषु ये यजामहं करोति इति तदनुयायव्यतिरिक्तेषु इत्यर्थः ननु उपसंहारात् पर्युदासस्य भेदेव न स्यात् पर्युदासाश्रयणपक्षे यतिषु ये यजामहं करोति इति सामान्यशास्त्रेण यागसामान्ये प्राप्तस्य ये यजामः इति मन्त्रस्य नानुयायेषु ये यजामहं करोति इति विशेषशास्त्रेण अनुयायव्यतिरिक्तविषयत्वे यागविशेषे संकोचनात् पर्युदासस्य उपसंहारात् भेदेव न स्यात् सामान्यतः प्राप्तस्य विशेषे संकोच उपसंहारः सामान्यतः प्राप्तस्य विशेषव्यतिरिक्तसामान्यविषयसंकोचः पर्युदासः यथा पुरोडाशं चतुर्धा करोति पुरोडाशसामान्ये प्राप्तस्य चतुर्धा करणस्य आग्नेयं चतुर्धा करोति इति आग्नेयमात्रे विशेषे संकोचः उपसंहारः प्रकृते च यतिषु ये यजामहं करोति इत्यादिना यागसामान्ये प्राप्तस्य
ये यजामहम् इति मन्त्रस्य नानुयाजेषु इत्यादिना यागविशेषात् अनुयाजरूपात् अन्यमात्रे यागविशेषे संकोचः इति उपसंहारात् परिविदासस्य भेदः स्पष्ट एव। तस्मात् संकोचार्थः उपसंहारः, सामान्यप्राप्तस्य विशेषमात्रसंकोचार्थः इति तदर्थः। परिविदासस्तु तदन्यमात्रसंकोचार्थः, सामान्यप्राप्तस्य विशेषा अन्यमात्रसंकोचार्थः इति यावत्। एवं प्रकारेण उपसंहारात् परिविदासस्य भेदात् तयोरभेदापत्तिरूपदोषो न संभवति। वार्तिके तु परिविदासस्य विज्ञेयो यत्रोत्तरपदेन नै इति प्रत्ययातिरिक्तेन नाम्ना धातुना वा नयः सम्बन्धे परिविदास इत्युक्तम् इति तयोः भेदः स्पष्ट एव। यत्र तु परिविदासः आशयितुं न शक्यते तत्र विकल्पप्रसक्तापि निषेधेव आश्रयते गत्यन्तराभावात्। यथा नातिरात्रे षोडशिनं गृह्णाति इत्यादौ अत्र अतिरात्रे षोडशिनं गृह्णाति इति शास्त्रप्राप्तषोडशिग्रहणस्य निषेधात् विकल्पप्रसक्तावपि न परिविदास आश्रयते असम्भवात्। यद्यत्र नयर्थस्य अभावस्य षोडशपदार्थेन अन्वयः तदा अतिरात्रे षोडशिव्यतिरिक्तं गृह्णाति इति वाक्यार्थबोधः स्यात्, सा च न सम्भवति। अतिरात्रे षोडशं गृह्णाति इति प्रत्यक्षविधिविरोधात्। यदि च नयर्थस्य अतिरात्रपदार्थेन सह अन्वयः तदा अतिरात्रव्यतिरिक्ते षोडशं गृह्णाति इति वाक्यार्थबोधः स्यात्, सोऽपि न सम्भवति। अतिरात्रे षोडशं गृह्णाति इति अतिरात्रे ग्रहणविरोधात् तत्रापि प्रत्यक्षविधिविरोधः। अतः अनन्यगत्या शास्त्रप्राप्तषोडशिग्रहणस्यैव निषेधः अङ्गीकर्तव्यः। विकल्पः भवति चेदपि स्वीकर्तव्येव आपतति। एवञ्च यत्र तस्य व्रतम् इत्युपक्रमः नास्ति, विकल्पप्रसक्तिश्च नास्ति, तत्र प्रतिषेधो भवति। यथा न कलञ्जं वक्ष्येति। यत्र तु विकल्पप्रसङ्गेपि परिविदासः आशयितुं न शक्यते तत्र प्रतिषेधेव स्वीक्रियते। यथा नातिरात्रे षोडशं गृह्णाति इत्यादौ। अत्रायं विशेषः, विकल्पे प्रसिद्ध्यमानस्य अनर्थहेतुत्वं नास्ति। नातिरात्रे षोडशं गृह्णाति इत्यत्र विकल्पप्रसङ्गेपि यदि षोडशिग्रहणस्य प्रतिषेध एव स्वीक्रियते तदा प्रसिद्ध्यमानस्य अनर्थहेतुत्वस्वीकारात् षोडशिग्रहणस्यापि कलञ्जभक्षणादिवत् प्रसिद्ध्यमानत्वेन अनर्थहेतुत्वात् अर्थत्वं न स्यात्। यत्र प्रतिषेधस्य विकल्पापादकत्वं तत्र एकस्य प्रतिषेधेपि न प्रसिद्ध्यमानस्य अनर्थहेतुत्वं। तर्हि कुत्र अनर्थहेतुत्वमिति चेत् यत्र विकल्पो नास्ति, प्राप्तिश्च रागतः, प्रतिषेधश्च पुरुषार्थः, तत्र प्रसिद्ध्यमानस्य अनर्थहेतुत्वं। यथा न कलञ्जं भक्ष्ये इत्यादौ कलञ्जभक्षणादेः, तत्र भक्षणनिषेधस्यैव पुरुषार्थत्वात् षोडशिग्रहणविदितप्रतिषेधयोः उभयोरपि कर्तृर्थत्वात् तत्र प्रसिद्ध्यमानस्य न अनर्थहेतुत्वम्। अत्र तु कलञ्जभक्षणादिप्रतिषेधस्यैव पुरुषार्थत्वं न तु तद् अनुष्ठानस्येति प्रसिद्ध्यमानस्य कलञ्जभक्षणब्राह्मणहननादेः अनर्थहेतुत्वमेव। ननु शास्त्रप्राप्तस्य षोडशिग्रहणस्य शास्त्रेण प्रतिषेधे विकल्पः स्वीकृतः। तद्वत् शास्त्रप्राप्तस्य दानहोमादिकस्य प्रतिषेधे विकल्पेव स्यात्। यथा दीक्षितो न ददाति न जुहोति इत्यादौ शास्त्रप्राप्तदानहोमादीनां निषेधात् विकल्प एव स्यात्। शास्त्रप्राप्तस्य शास्त्रान्तरेण प्रतिषेधादिति चेत् स्वतः पुरुषार्थभूतदानहोमादीनां पुरुषार्थत्वेनैव शास्त्रप्राप्तिकृत्वर्थत्वेनैव च प्रतिषेध इति उभयोः तुल्यार्थत्वाभावेन विकल्पापत्तिः। किञ्च रागतः प्राप्तस्य पुरुषार्थत्वेन प्रतिषेधे प्रसिद्ध्यमानस्य कलञ्जभक्षणादिवत् अनर्थहेतुत्वस्वीकारात् न दानहोमादेः प्रसिद्ध्यमानस्यापि अनर्थहेतुत्वं सम्भवति तस्य रागतः प्राप्त्यभावात्। अर्थवादमीमांसा। सर्वार्थवादसाधारण्येन अर्थवादस्य लक्षणं निरूप्यते। प्राशस्त्यनिन्दान्यतरप्रतिपादकं वेदवाक्यमिति। अर्थवादस्य लक्षणया प्राशस्त्यनिन्दान्यतरप्रतिपादकत्वेन इदं लक्षणं सङ्गच्छते। अर्थवादवाक्यानां यथाश्रुतार्थप्रतिपादने प्रयोजनाभावात् विधेययागादेः अप्राशस्त्यञ्च लक्षणया प्रतिपादयति इति अङ्गीक्रियते। स्वार्थमात्रपरत्वे सहसद्रूपसिद्धार्थबोधकत्वेन अनर्थक्यं स्यात्। एवं स्वाध्यायोऽध्येतव्य इति अध्ययनविधिना बोधितस्य सकलस्य वेदस्य प्रयोजनवदर्थबोधकत्वरूपसिद्धान्तस्य भङ्गापत्तिश्च। अर्थवादविभागः स च अर्थवादः द्विविधः, विधिशेषः निषेधशेषश्चेति। वायव्यं श्वेतमालभेतभूतिकामा इत्यादौ विधिसन्निधौ श्रूयमाणः वायुर्वेख्यपिष्ठादेवता इत्यादयः अस्य प्राशस्त्यरूपस्य विधिशेषस्य अर्थवादस्य विधेयवायव्ययागस्य प्राशस्त्यबोधकतया अर्थवत्वम्।
एवं बर्हिषि रयतन्नदेयम् इत्यादि निषेधशेषस्य सोरोधीत् यदरोधीत् तद्रुद्धस्य रुद्धत्वम् इत्याद्यर्थवादस्य निषेध्य रयतदानस्य निन्दाबोधकत्वेन अर्थवत्वम् एताश प्राशस्त्याप्राशस्त्यबोधक अर्थवादयोः क्रमेण विधिनिषेधवाक्याभ्याम् एकवाक्यत्वम् अङ्गीकृत्य धर्मप्रामाण्यं प्रतिपादनीयम्। आलस्यादिवशात् अप्रवर्तमानस्य पुरुषस्य यागादौ रुच्युत्पादनद्वारा विध्यर्थवादानां प्रामाण्यं निषेधशेषाणां तु निषेध्य कलञ्जभक्षणादेः यागे रयतदानादौ च रागतः प्रवर्तमानपुरुषस्य अरुच्युत्पादनद्वारा निषेधवाक्येन सह एकवाक्यत्वम् अङ्गीकृत्य प्रामाण्यं। स चायम् अर्थवादः पुनः प्रकारान्तरेण त्रिविधः गुणवादः अनुवादः भूतार्थवादश्चेति। विरोधे गुणवादस्यादनुवादोऽवधारिते भूतार्थवादस्तद्धानादर्थवादस्थिता मतः। प्रमाणान्तराविरोधे सति अर्थवादः गुणवादः यथा आदित्यो यूपा इत्यादि। यूपादित्याभेदस्य प्रत्यक्षता बाधितत्वेन आदित्यवत् उज्ज्वलस्वरूपगुणः अनेन लक्षणया प्रतिपाद्यते। प्रमाणान्तरावगतार्थबोधकार्थवादः अनुवादः यथा अग्निर्हिमस्य भेषजम् इति। अत्र हिमविरोधित्वम् अग्नौ प्रत्यक्षसिद्धं प्रमाणान्तरविरोधप्रमाणान्तरप्राप्तिरहितः अर्थवादः भूतार्थवादः यथा इन्द्रो वृत्राय वज्रमुदयश्चत इति। एवञ्च विध्यर्थवादादिरूपस्य पंचधा विभक्तस्य सर्वस्यापि वेदस्य साक्षात् परम्परया च यागादिधर्मप्रतिपादकत्वेन प्रामाण्यं सिद्धं। सोऽयं धर्मः यदुद्देशेन विहिता तत्फलहेतुः ईश्वरार्पणबुद्ध्या क्रियमाणः पापक्षयद्वारा चित्तशुद्धिद्वारा वा मोक्षहेतुः। यत्करोषि अस्नासि यज्जुहोषि तदासि यत् तत्कुरुष्व मदर्पणम् इति गीतावाक्यरूपस्मृतिः प्रमाणं। स्मृतेस्तु श्रुतिमूलकतया प्रामाण्यं सिद्धान्तितम्। इदानीं प्रतिपादितस्य विषयस्य सारः उच्यते। अत्र पाठे नामधेयानां विचारः कृतः। मत्वर्थलक्षणाभयात् वाक्यभेदभयात् तत्प्रख्यन्यायात् तद्व्यपदेशन्यायाश्च निमित्तचतुष्टयात् उद्भिदादिशब्दानां कर्मनामधेयत्वं स्वीक्रियते इति प्रतिपादितम्। तदनन्तरं निषेधानां विचारः कृतः। तत्र प्रतिषेधः पर्युदासः इति निषेधस्य दैविध्यमुक्तं। पर्युदासः कुत्र आचरणीयः तस्य व्रतम् इत्युपक्रमानुरोधेन नेख्येतोद्यन्तमादित्यम् इत्यादौ पर्युदास एव आचरणीयः न तु प्रतिषेधः। एवं नातिरात्रे षोडशं गृह्णाति अतिरात्रे षोडशं गृह्णाति इत्यत्र विकल्पेव आचरणीयः इत्यादिकं निषेधमीमांसा कृता। तदनन्तरम् अर्थवादस्य मीमांसा कृता। अर्थवादस्य द्वैविध्यमुक्तं विधिशेषरूपः अर्थवादः निषेधशेषरूपः अर्थवादः। विधिशेषभूतस्य अर्थवादस्य वायुर्वेक्षेपिष्टा देवता इत्यादिकम् उदाहरणं दत्तम्। एवं बर्हिषि रयतन्नदेयम् इत्यादीनां निषेधशेषतया अर्थवादः यदरोधि तद्रुद्धस्य रुद्धत्वम् इत्यादीनां प्रतिपादितं। तदनु प्रकारान्तरेण अर्थवादस्य त्रैविध्यमुक्तं गुणवादः अनुवादः भूतार्थवादः। एवं अर्थवादं सपरिकरं निरूप्य सकलस्य मीमांसाशास्त्रस्य धर्मप्रतिपादने प्रयोजनवत्वम् उपपादितम् इति शम्। धन्यवादः।